ശ്രീമൻ മുപ്പത്തി ഏഴാം ദശകം കൃഷ്ണാവതാര പ്രസ്താവം സാന്ദ്രാനന്ദധനോഹര ननु पुरा दैवासुरे सङ्गरे त्वत्कृतापि कर्मशेषवशतो ये यतेन या ता गतिं तेषां भूतलजन्मनादिति भारेण दूरार्दिता भूमिप्रापविरिञ्जमाश्रितपदं देवै पुरेवागतेः हा दुर्जनभूरिभारमधितायां पाथो निधौ पादुगाम् एतां पालय हन्त मे विवसता सम्पृच्छ मान् इत्यादिप्रचुरप्रलाभविवशायाम् आलोक्यधातामहीं देवानाम् वदनानि वीक्ष्य परितो दध्यौ भवन्दं हरे सत्यं धरित्र्या वचो नन्वस्या भवताञ्जरक्षणविधौ दक्षोव लक्ष्मीपति सर्वे सर्वपुरःसरा वयमितोऽगत्वा पयोवारिधिं तं तंस्तुमगे जवा ययुस्साकं तवागेदनं ते मुग्धानिलशालि दुग्धजलधेऽस्तिरङ्गता सङ्कदा यावत् त्वत्पदचिन्तनैगमनसस्तावत्स पाथो जभू हृदये निशम्य सकलानानन्दयन् नो आख्यातः परमात्मना स्वयमघम् वाक्यं तदाकर्ण्यतां जाने दीनदशामघम् दिविशदाम् भूमेश्च भीमैर्नृपैस्तक्षेवाय भवामि यादवकुले सोऽगं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनं श्रुत्वा कर्णरसायनौ तव च सर्वेषु निरुवाभिदस्वान्देष्वीश गतेषु तावककृपा पीयूषतृप्रात्मसु विख्याते मथुरापुरे किल भवत्सान्निध्यपुण्योत्तरे धन्याम् देवकनन्दना उदभद्राजा सशूरात्मजः उद्वागावसितौ तदीयसगज कंसोऽथ सम्मानयन्नेतौ सूततया गतः पथिरथ व्योमोत्थया त्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुत्वाव हन्ते सन्द्रासा सदुहन्तुमन्त्य गगतां तन्वीं कृपाणीमधाल् गृह्णानश्चिगुरेषु तां खलमदि शौरेश्चिरं सान्त्वनैर्नो मुञ्जन् पुनरात्मजार्पणगिरा प्रीतोथयातो यातो गृगान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देव पुष्टकरुणा दृष्टा हि धीरकदा तावत् त्वन् मनसैव नारदमुनिः प्रोजे स भोजेश्वरम् यूयन्नन्वसुराः सुराश्च यदवो जानासि किन्न प्रभो मायावी सहरिर्भवद्वधकृते भावी सुरप्रार्थनादित्याकर्ण्य यदूनदूधुन शौरेश्च सूनू सप्तमगर्भदा महिपतौ त्वत्प्रेरणान्मायया नीतेय माधव रोहिणीं त्वमपि भो सच्चित्सुखैगात्मक देवक्या जठरं विवेशिथ विभ संस्तूयमानः सुरैः कृष्ण पिधुयरोग बडलि भक्तिं वरां देहि मे